इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका मुदिता वेतालः। आदौ मुख्यवार्ताः। भारतम् अर्जेंटीना देशौ सामरिक सहभागिताम् इतोपधिकं सुदृढं कर्तुं व्यापार रक्षां च समेत्य विविध क्षेत्रेषु सहकार्यं संवर्धनाय सहमतौ स्तः। प्रधानमन्त्री नरेन्द्र मोदी निज पञ्चदेशानां यात्रायाः चतुर्थे चरणे अद्य प्रातः ब्राजील देशं प्राप्तवान्। ब्रिक्स शिखर सम्मेलनस्य 17 संस्करणे भागग्रहणाय अद्य प्रातः कालादेव हिमाचल प्रदेशस्य अधिकांश भागेषु प्रचण्ड वृष्टिः जायमानास्ति। ऋतुविभागेन 9 मण्डलेषु आकस्मिक जलाप्लावस्य सञ्चेतना प्रसारितास्ति। आशुरा ए मोहर्रम इत्यस्य मुस्लिम धर्मावलम्बिनः पर्व श्रद्धया राष्ट्रस्य नैकेषु स्थलेषु परिपाल्यते। अमेरिकीयेन उद्यमिना एलन मस्क इत्यनेन नूतन राजनीतिक दलस्य घोषणा कृता। अमेरिकायाः टेक्सास राज्ये सहसा आगतेन जलौघेन 51 जनाः मृताः। मृतकेषु 15 बालाः अपि सम्मिलिताः सन्ति। अपि च क्रिकेट क्रीडायाम् इंग्लैंड दलेन द्वितीय टेस्ट क्रीडायाः अन्तिमे दिने जलपान अवकाशं यावत् 10,100 धावनाङ्काः विरचिताः। अथ वार्ताः विस्तरेण। ब्राजील देशस्य रियो डी जेनेरो स्थले अद्य ब्रिक्स शिखर सम्मेलनस्य 17 संस्करणं समारभते। सदस्य देशानां मध्ये सहयोग संवर्धनार्थं आयोज्यमाने एतस्मिन् शिखर सम्मेलने प्रधानमन्त्री नरेन्द्र मोदी सहभागितां समाचर्य विचार विमर्शं करिष्यति। एतस्मिन् शिखर सम्मेलने वैश्विक शासन परिष्कारे, जलवायु परिवर्तन समाह्वानेषु, आर्टिफिशियल इंटेलिजेंस इत्यनेन सम्बद्धेषु अथ अन्येषु अपि अनेकेषु प्रकरणेषु चर्चा भविष्यति। एतत् अतिरिच्य प्रधानमन्त्री मोदी तत्र अन्यैः वैश्विक नेतृभिः समं द्विपक्षीयाः वार्ताः अपि करिष्यति इति सूच्यते। ध्येयं यत् द्विदिवसीये एतस्मिन् शिखर सम्मेलने सहभागानन्तरं प्रधानमन्त्री मोदी ब्राजीलिया स्थलं गमिष्यति। एतस्मिन् यात्राकाले प्रधानमन्त्री मोदी भारत ब्राजील देशयोः मध्ये सम्बन्धाः सुदृढाः कर्तुं ब्राजील देशस्य राष्ट्रपतिना लुइस इन्सियो लुला दा सिल्वा इत्यनेन समं मन्त्रणां करिष्यति। अवधेयमस्ति यत् प्रधानमन्त्री मोदी अर्जेंटीना देशस्य सफल यात्रायाः अनन्तरं निज पञ्चदेशानां यात्रायाः चतुर्थे चरणे अद्य प्रातः ब्राजील देशस्य नगरं रियो डी जेनेरो इत्यत्र प्राप्तवान्। इतः पूर्वं यात्रायाः तृतीये चरणे अर्जेंटीना देशं प्राप्तवान् प्रधानमन्त्री मोदी गतदिने तत्रत्यं राष्ट्रपतिं जेवियर माइली इत्येतं सम्मिल्य प्रतिनिधिमण्डलस्तरीयां चर्चा कृतवान्। अत्र चर्चायां द्विपक्षीय सम्बन्धगतेषु अनेकेषु अपि प्रकरणेषु चर्चा समाचारिता। तावत् ब्यूनस आयर्स इति स्थलात् गमनात् प्राक् प्रधानमन्त्री मोदी तत्र महात्मा गान्धेः अथ गुरुदेवस्य रवीन्द्रनाथ टैगोर वर्यस्य प्रतिमयोः पुष्पाञ्जलिम् अपि अर्पितवान् आसीत्। केन्द्रीय गृह सहकारिता मन्त्री अमित शाहः देशस्य आर्थिक विकासं संवर्धयितुं सहकारी संस्थानां महत्वपूर्ण भूमिका विषये बलं प्रदत्तवान्। अमित शाहः गुजरातस्य आणन्दस्थले अमूल समवायस्य अथ राष्ट्रिय दुग्ध विकास मण्डलस्य विविध विकास कार्याणाम् उद्घाटनं कृत्वा सहकार मन्त्रालयस्य चतुर्वर्षपूर्त्यावसरे आयोजितं कार्यक्रमं सम्बोधयति स्म। एतस्मिन् अवसरे अमित शाहः प्रख्यातस्य विचारकस्य अथ शिक्षाविदः डॉक्टर श्यामा प्रसाद मुखर्जी वर्यस्य जयन्तीम् उपलक्ष्य तस्मै श्रद्धांजलिमपि समर्पितवान्। आज का दिन एक रूप से बहुत महत्वपूर्ण दिन है। 1901 में आज के दिन ही श्यामा प्रसाद मुखर्जी का जन्म हुआ था। देश की जनता श्यामा प्रसाद जी को कश्मीर के साथ जोड़कर देख रही। वही एक नेता था जिसने देश में
दो प्रधान, दो विधान, दो निशान नहीं चलेंगे नारे के साथ अपने स्वयं का बलिदान कश्मीर के लिए देने का काम किया। लोकसभा अध्यक्षः ओम बिरला, केन्द्रीय मन्त्री भारतीय जनता पार्टीति दलस्य राष्ट्रिय अध्यक्षः जगत प्रकाश नड्डा, राज्यसभायाः उपसभापतिः हरिवंश नारायण सिंहः, अन्य नेतारश्च संविधान सदनस्य केन्द्रीय कक्षे भारतीय जनसंघस्य संस्थापकस्य डॉक्टर श्यामा प्रसाद मुखर्जी इत्यस्य 25-तम जयन्त्यवसरे तस्मै पुष्पाञ्जलिः अर्पितः। अत्रावसरे श्री वैष्णवेन अपि भारतीय भाषाणां महत्वे डॉक्टर मुखर्जी वर्यस्य योगदानं प्रशंसितम्। रक्षामन्त्री राजनाथ सिंहः श्वः नवदिल्ल्याम् ऐषमः नियन्त्रक सम्मेलनस्य उद्घाटनं करिष्यति। अत्र त्रिदिवसीय सम्मेलनस्य आयोजनं रक्षा लेखा विभाग DAD इति करिष्यति। एकस्मिन् वक्तव्ये रक्षामन्त्रालयेन उक्तं यत् अस्मिन् सम्मेलने आय व्ययं लेखा परिष्कारम्, आन्तरिक लेखा परीक्षा पुनर्गठनं, सहयोगी शोधः, मूल्य निर्धारक नवाचारः, क्षमता निर्माण प्रभृति क्षेत्राणि समावेशस्य 8 उच्चस्तरीय सत्राणि भविष्यन्ति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। आशुरा ए मुहर्रम इत्यस्य मुस्लिम धर्मावलम्बिनः पर्व श्रद्धया राष्ट्रस्य नैकेषु स्थलेषु परिपाल्यते। इदं पर्व मुस्लिम सम्प्रदायस्य अवतारीभूतस्य मोहम्मद वर्यस्य प्रपौत्रस्य हजरत इमाम हुसैनस्य आत्माहुति दिवसत्वेन आयोज्यते। यो हि सत्यस्य प्रतिस्थापनायै करबालायाः समराङ्गणे वीरगतित्वम् अवाप्तवान्। एतस्मिन् आयोजने मुस्लिम धर्मावलम्बिनः विशेषतः शिया सम्प्रदायिकाः ताजिया इत्याख्यया सुसज्जितया यात्रया सह बलिदानं स्मरं ददन् च अस्य पर्वणः पालनं कुर्वन्ति। प्रधानमन्त्री नरेन्द्र मोदी हजरत इमाम हुसैन इत्यस्य बलिदानं स्मरितवान्। सोशल मीडिया सन्देशे श्रीमोदी अवदत् यत् हजरत इमाम हुसैनः धर्मप्रतिबद्धतायाः उपरि बलं प्रदत्तवान्, जनान् प्रतिकूलतायाः सम्मुखे सत्यस्य समर्थनाय च प्रेरितवान्। अमेरिकीयेन उद्यमी एलन मस्क इत्यनेन नूतन राजनीतिक दलस्य घोषणा कृता। अस्य राजनीतिक दलस्य नाम अमेरिका पार्टी भविष्यति। अस्योद्देश्यं रिपब्लिकन अथ डेमोक्रेट पार्टी दलाभ्यां समाह्वान प्रदानं वर्तते। स्वस्य सोशल मीडिया प्लेटफॉर्म X इत्यत्र अमुना दलस्य घोषणां विधाय उभाभ्यां प्रमुखदलाभ्याम् उपरि अनियन्त्रित सर्वकारीय व्ययस्य, भ्रष्टाचारस्य च आरोपं स्थापितम्। अमेरिकायाः टेक्सास राज्ये सहसा आगतेन जलौघेन 51 जनाः मृताः। मृतकेषु 15 बालाः अपि सम्मिलिताः सन्ति। तीव्रवर्षायाः कारणेन गुआडाल्यूप नद्याः जलस्तरं होरात्रये 30 फीट परिमितं वर्धितं, येन एषा दुर्घटना दुरापादिता। इदानीं यावत् 850 यावत् जनाः सुरक्षिताः। ऋतुविभागेन क्षेत्रे इतोपि अधिकवर्षायाः आशंका प्रकटिता। अद्य प्रातः कालादेव हिमाचल प्रदेशस्य अधिकांश भागेषु प्रचण्डवृष्टिः जायमानास्ति। ऋतुविभागेन मण्डी, कांगड़ा, सिरमौर मण्डलेषु इतोपि प्रचण्डवृष्टिपरा रेड अलर्ट इत्याख्या सञ्चेतना प्रसारिता अस्ति। बर्मिंघम नगरस्य एस्बॉस्टन क्रीडाङ्गणे आतिथेय इंग्लैंड दलं विरुध्य क्रिकेट क्रीडायां भारतं द्वितीय टेस्ट क्रीडायाः अन्तिमे दिने सम्प्रति इंग्लैंड जलपानम् अवकाशं यावत् 5 क्रीडकानां हानौः पुरस्सरं 10,100 धावनाङ्काः विरचिताः। इति वार्ताः।